సంస్కృతం సంస్కృతి కార్తీక సమారాధన సభలో శ్రీమాన్ గారిచే రచింపబడిన कल्पितरूप अस्मिन् लोके जीवो शक्तः विधिकृतभूमौ कल्पितरूपः गमनागमनं विधिना लिखितं गमनागमनं विधिना लिखितं तावक कार्यं वीक्षणमेव तावक कार्यं वीक्षणमेव शृणु रे मानस तत्त्वविचारं दूरीकुरु तव गाथे मोहम् नतन भूमौ नाट्यं कृत्वा नतन भूमौ नाट्यं कृत्वा समये गच्छति जीवसमूहः समये गच्छति जीवसमूहः दृष्ट्वा दृष्ट्वा मा कुरु जां दृष्ट्वा दृष्ट्वा मा कुरु चिन्तां जीवनयोधे धर्मयशति जीवनयोधे धर्मयशति शृणु रे मानस तत्त्वविचारं दूरीकुरु तव गाथे मोहम् इन्द्रियपटलम् एकीकृत्य इन्द्रियपटलम् एकीकृत्य दृष्टिं स्थापय जगतां नाथे इन्द्रियपटलम् एकीकृत्य दृष्टिं स्थापय जगतां नाथे यावदेहं तावत् शक्या यावदेहं तावत् शक्या महोपकारं कुरु सर्वेषां महोपकारं कुरु सर्वेषां शृणु रे मानस तत्त्वविचारं